ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः तत्र दीर्घेकारान्तानां शब्दानां मध्ये प्रथमः एव शब्दः यः पठितः गौरी इति, तस्य अवशिष्टानां रूपाणां विषये चिन्तनं कृतं। तत्र नाम सम्बोधनादारभ्य नदीकार्यं तत्र भवति। अम्बार्थनद्योर्हरस्वः आण्नद्याः ह्रस्वनद्या पूर्वट् ङेनां नद्यां निभ्यः इति मुख्यतया 4 सूत्राणि नदीकार्यसम्बन्धीनि भवन्ति, तानि अत्र प्रवर्तितानि। हे गौरी गौर्यै गौर्यै इत्यादीनि रूपाणि च तत्र साधितानि। तदनन्तरं तत्र नाम वाणी नदी इत्यादयः अपि शब्दाः एवमेव भवन्ति इत्यपि तत्र अस्माभिः विचारः कृतः। ततश्च तत्र विशिष्य सखीशब्दविषये तत्र अस्माभिः पठितं। तत्र अस्माभिः दृष्टं यत् सखी शब्दः तत्र स्त्रीलिङ्गे भवति। सख्यशिश्विति भाषायाम् इत्यनेन यदा वयं ङीषं कुर्मः तदा सः शब्दः सिद्धः भवति। ततः प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति अस्याः परिभाषायाः प्रवृत्तेः तत्र यथा सखी इति शब्दे अनङ् इति कृतः, णिद्वद्भावः इति च कृतः, तथा अत्रापि प्राप्यमाणः आसीत्। तथा चेत् तर्हि सखी सख्यौ सख्यः इत्येवं रीत्या रूपाणि न स्युः, अपि तु सखा सखायौ सखायः इत्यादीनि रूपाणि स्त्रीलिङ्गे अपि स्युः। स्त्रीलिङ्गे तु तानि नेष्टानि। अतः तत्र परिभाषा काचित् पठिता अस्माभिः। आदौ तत्र व्याख्यात्रा उक्तं प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणात् अनङि णिद्वद्भावे च प्राप्ते विभक्तौ लिङ्गविशिष्टाग्रहणं, नाम विभक्तौ लिङ्गविशिष्टस्य ग्रहणं न भवति इति तत्र अस्माभिः पठितं। नाम विभक्तिं निमित्तीकृत्य यदि किमपि कार्यं कर्तव्यं वर्तते तर्हि तत्र लिङ्गविशिष्टस्य ग्रहणं न भवति इति परिभाषायाः अर्थः दृष्टः। तस्मात् अत्र अनङ् णिद्वद्भावश्च लिङ्गविशिष्टपरिभाषां पुरस्कृत्य प्रवर्तनं नार्हति। अतः सखी सख्यौ सख्यः इत्यादीनि रूपाणि तत्र गौरीवदेव सर्वाणि अपि सिद्ध्यन्ति। तदनन्तरं लक्ष्मीशब्दविषये विशेषः दृष्टः। तस्य शब्दस्य ञन्तत्वं न भवति। तत्र तद् उणादिसूत्रेण सिद्धं भवति। अतः कृत्वा एव तत्र सुप्रत्ययः यः भवति तस्य अङ्यन्तत्वात् सोर्लोपः हल्ङ्यादिना इति सूत्रेण न भवति। लक्ष्मीः इति रूपं साधितम्। अन्यानि च रूपाणि गौरीशब्दवत् तत्र अस्माभिः उच्चारितानि। शेषं गौरीवत् इति मूले अपि च उक्तं। तदनन्तरं तरितन्त्र्यादयः तत्र तन्त्रिभ्य ईः इत्यादिना सूत्रेण तत्र ई प्रत्यये सति तरीः स्तरीः तन्त्रीः इत्यादयः प्रयोगाः अपि तत्र अस्माभिः पठिताः। तत्र स्त्री हे नैव नाम तरीः स्तरीः तन्त्रीः इत्यादीनि तत्र रूपाणि साधितानि। अत्रापि अङ्यन्तत्वात् सोः लोपः
न भवति इति अपि अस्माभिः तत्र पठितम्। ततः स्त्रीशब्दविषये कश्चन विशेषः पठितः। तत्र स्त्री इति प्रथमाविभक्तेः एकवचने रूपं पठितं। सम्बोधने तु हे स्त्री इत्येव रूपं गौरीवत्, परन्तु अजादिः विभक्तिः यदा परतः भवति तदा तत्र केचन विशेषाः अस्माभिः श्रुताः। यथा स्त्रियाः इति सूत्रमेकं पठितं। तत्र स्त्रीशब्दस्य इयं स्यात् अजादौ प्रत्यये परतः इति तस्य सूत्रस्य अर्थः दृष्टः। स्त्रियौ स्त्रियः इति तत्र इयङि सति अस्माभिः तत्र रूपाणि साधितानि। अमिषसि तु अयम् इयङ इति आदेशः विकल्पेन भवति इति कृत्वा तत्र भिन्नमपि नाम अन्यदपि सूत्रं तत्र विकल्पविधायकम् अस्माभिः पठितं। वांशसोः इति तस्य अर्थः दृष्टः। अमिषसि च स्त्रियाः इयं वा स्यात् इति। अतः स्त्रियां स्त्रीं, स्त्रियौ स्त्रियः स्त्रीः, नाम द्विवचने तु इयं भवत्येव, परन्तु एकवचने बहुवचने च अत्र विकल्पेन भवति। ततः स्त्रिया स्त्रियै स्त्रियाः स्त्रियोः इत्यादीनि रूपाणि पठितानि साधितानि। षष्ठीबहुवचने तत्र मूले विशेषः उक्तः यत्परत्वात् तत्र नुडेव भवति। स्त्रीणां, स्त्रियां, स्त्रियोः, स्त्रीषु इत्यादीनि अन्यानि चापि रूपाणि तत्र साधितानि। स्त्रियम् अतिक्रान्तः अतिस्त्रिः आमां स्त्रीषु नाम स्त्रीशब्दस्य एव सर्वाणि रूपाणि तत्र अस्माभिः गतपाठे पठितानि। तत्र गतपाठस्य अन्ते च व्याख्यायाः पङ्क्तयः इत्थम् आसन्। स्त्रीणामिति कृते नुटि अजादिविभक्त्यभावान्नेयं, स्त्रियामिति ङेराम् इयं। समीचीनं। ततः अथ प्रसङ्गात् पुंसि नपुंसके च स्त्रीशब्दस्य विशेषं दर्शयति इति किञ्चिद् अग्रिमस्य तत्र विषयस्य आरम्भाय या पङ्क्तिः व्याख्यायाम् उक्ता तस्याः पङ्क्तेः ईषदेव तत्र अस्माभिः पठनं कृतं। नाम प्रसङ्गवशात् पुल्लिङ्गे नपुंसकलिङ्गे च यदा स्त्रीशब्दः तत्र समासशक्तिकारणात् अस्माकं सविधे लब्धः भवति समासे, तदा तत्र केचन विशेषाः भवन्ति। तान् विशेषान् इतः परं ग्रन्थकारः कथयिष्यति। ते च विशेषाः अस्माभिः अस्मिन् अद्यतनपाठे पठिष्यन्ते। एतावान् भागः अस्माभिः गतपाठे चर्चितः। अयं च त्रयोदशः पाठः अस्माकं क्रमे तत्र प्रवृत्तः। क्षन्तव्यः, 12 पाठः अस्माकं क्रमे प्रवृत्तः। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य अस्य तत्र 13 पाठः अग्रे आरब्धः भवति। समीचीनम्। अतः तत्र वयम् अधुना अग्रे पठामः। व्याख्याता कथयति स्त्रियम् अतिक्रान्तः अतिस्त्रिः इति। मूले पश्यन्तु, स्त्रियम् अतिक्रान्तः अतिस्त्रिः इति कथं सिद्ध्यति इदं? तत्र कथयति अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति समासः। नाम एतेन वार्तिकेन, इदं वार्तिकम् अस्माभिः अग्रे पठिष्यते, एतेन वार्तिकेन समासो भवति। एवं खलु, नाम स्त्रियम् अतिक्रान्तः इति लौकिकविग्रहः, स्त्री अति इति अलौकिकविग्रहः। एतेन वार्तिकेन समासः भवति। अति इत्यस्य उपसर्जनसंज्ञा भवति। उपसर्जनं पूर्वमित्यनेन अति इत्यस्य पूर्वनिपातः भवति। अतिस्त्री इति स्थितिः लभ्यते। नाम येन स्त्रियाः अतिक्रमणं कृतं कस्मिंश्चिदपि विषये, सः अतिस्त्रिः इति भवति। एवं खलु। तर्हि एतावता किं लब्धं? नाम समासप्रक्रियायाम् एतावता किं लब्धम्? अतिस्त्री इति लब्धं। सम्यक्। ततः कथयति गोस्त्रियोरुपसर्जनस्य इति ह्रस्वत्वम्।
एतेन सूत्रेण तत्र अतिस्त्री इत्यत्र अन्ते यः ईकारः वर्तते खलु तस्य ह्रस्वः विधीयते, अतिस्त्री इति आगच्छति। ततः सुप्रत्ययः। व्याख्याता कथयति दीर्घज्ञन्तत्वाभावात्। अत्र अन्ते ङी अस्ति, अङ्गीकुर्मः। स्त्री इत्यस्मिन् शब्दे अस्माभिः तत्र टिदन्तत्वात् ङीप् इति प्रतिपादितः खलु गतपाठे। ड्रट् प्रत्ययः भवति खलु। स्त्यायते अस्यां शुक्रशोणिते इत्यादि व्युत्पत्तिं पुरस्कृत्य ड्रटि सति स्त्री इति शब्दः ङन्तः खलु साधितः। अतः प्रकृते स्त्री इति शब्दः ङन्तः, परन्तु गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वविधानसामर्थ्यात् अधुना अत्र एषः स्त्रीशब्दः दीर्घज्ञन्तः नास्ति, ह्रस्वज्ञन्तः वर्तते, तत्रापि समासे। एवं खलु। अतः प्रकृते तदेव कथयति ङन्तत्वाभावात् ईकाररूपज्ञन्तत्वाभावाद्वा, नाम ईकाररूपज्ञन्तत्वम् अस्य नास्ति, अस्य तु ह्रस्व इकाररूपज्ञन्तत्वं वर्तते इति कृत्वा हल्यादिलोपः न भवति। हल्याभ्यो दीर्घातस्सुतिस्य पृक्तं हल् तथा निष्कौषान्तिः इत्यादिषु खलु पठितं तद्वत् अत्र हल्यादिलोपः न भवति। समीचीनम्। अतः प्रथमा विभक्तेः एकवचने तत्र इदं रूपं सिद्धं भवति, अतिस्त्रिः इति। समीचीनम्। अग्रे कथयति अतिस्त्रियौ, नाम प्रथमाविभक्तेः द्विवचनस्य रूपम् अग्रे कथयन्नस्ति। अतिस्त्रियौ कथयति स्त्रियाः इत्यस्य अङ्गत्वात् तदन्ते अपि, एवं खलु, न आङ्गत्वात्, नाम आङ्गत्वम् अत्र वर्तते, नाम अङ्गाधिकारे स्त्रियाः इति सूत्रं पठितं वर्तते, एवं खलु। तदन्ते अपि एकदेशविकृतन्यायेन प्रवृत्तेः इयम् इति भावः इति। नाम अत्र नाम अङ्गाधिकारे स्त्रियाः इति सूत्रं भवति, अतः पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषया स्त्रीशब्दात् अजादिविभक्तौ परतः स्त्रीशब्दस्य इयङादेशः तु भवत्येव, परन्तु स्त्र्यन्तः यः शब्दः यस्य अन्ते स्त्रीलिङ्गं स्त्रीशब्दः भवति, यथा अतिस्त्री इति, तस्मात् अजादिविभक्तौ परतः अतिस्त्रीशब्दे अपि विद्यमानस्य स्त्रीशब्दस्य इयङादेशः भवति। समीचीनं। तर्हि तत्र किमुक्तं, तत्र किमुच्यते, नाम आङ्गत्वात् तदन्ते अपि एकदेशविकृतन्यायेन, नाम तत्र स्त्रीशब्दस्तु नास्ति, तत्र तु स्त्री इति शब्दः वर्तते इति चेत् तत्र एकदेशविकृतमनन्यवत्, नाम तस्य एकः एव देशः विकृतः वर्तते, अतः सः एकदेशः यः वर्तते, विकृतः यः एकदेशः वर्तते, सः अन्यवत् न भवति। छिन्नपुच्छेषु नि श्वत्वव्यवहारः भवत्येव। अत्र ईकारः ईरूपेण यदि परिवर्तितः तर्हि सः स्त्रीशब्दः एव वर्तते, अतः तद् शब्दे स्त्रीशब्दत्वम् आदाय तत्र इयं भवति, अतः द्विवचने अतिस्त्रियौ इति रूपं भवति, एवं खलु। अपि च न च अत्र एवं अस्माभिः शङ्कनीयं, नाम एकदेशविकृतन्यायः तत्र हल्यादिना, नाम प्रथमाविभक्तेः एकवचने हल्यादिना सोर्लोपे कर्तव्ये अपि स्वीक्रियताम् इति चेत् तथा न। तत्र तु हल्यादिसूत्रे दीर्घग्रहणसामर्थ्यात् एकदेशविकृतन्यायः न प्रवर्तते, दीर्घः एव ङी तत्र अपेक्षितः, अथवा प्रश्लेषः अस्माभिः तत्र पूर्वं साधितः, प्रश्लेषबलाद् वा तत्र नाम अस्माभिः नैव सः विचारः तु स्थानिवद्भावसन्दर्भे वर्तते। सत्यं सत्यम्। अस्तु, तर्हि तदेव दीर्घग्रहणसामर्थ्यात् अत्र एकदेशविकृतन्यायस्य प्रवृत्तिः
न भवति इति तत्र अवगन्तव्यम्। इयङादेशे कर्तव्ये तु तत्र दीर्घ ईकारस्य एव इयङादेशः भवतु स्त्रीशब्दस्य इति यः कोऽपि समयः नास्ति। अतः तत्र तु वयम् एकदेशविकृतन्यायं पुरस्कृत्य ह्रस्वः स्त्रीशब्दः अत्र अतिस्त्रीशब्दे लब्धः वर्तते यः, तस्यापि वयं तदन्तस्यापि वयम् अत्र इयङादेशं कर्तुं नूनमेव शक्नुमः। अतः अतिस्त्रियौ इति रूपं तत्र प्रथमाविभक्तेः द्विवचने अस्माकं सविधे सिद्धं भवति। समीचीनं। ततः अग्रे कथयति, अथ जस् टा ङि ङसि ङस् आम् ङि इत्येतेषु अतिस्त्रीशब्दस्य इयं न इत्येतत् श्लोकेन सङ्गृह्णाति इति। एवं खलु टा नाम एते सर्वेपि सर्वाः अपि अजादिविभक्तयः परिगणिताः अथवा अजादयः प्रत्ययाः परिगणिताः। टा ङे ङसि ङस् आम् ङि इत्येते। समीचीनं। कथयति अतिस्त्रीशब्दस्य, वस्तुतः समासविधानं कृत्वा अतिस्त्रि इति नाम ह्रस्व इकारान्तः लभ्यते शब्दः। इयं न नाम तत्र अत्र इयं न भवति इति एकेन श्लोकेन सङ्ग्रहं करोति, सङ्गृह्णाति। किं गुणाभावेन इत्यादिना। मूले पश्यन्तु, दीक्षितस्य एव एषा रचना भवति। तत्र उक्तं गुणाभावौ त्वनुद्भिः, नैव एवं न, गुणनाभावौ त्वनुद्भिः परत्वात् पुंसि बाध्यते। क्लीबे नुमातु स्त्रीशब्दः, क्लीबे नुमातु स्त्रीशब्दस्य इयम् इत्यवधार्यताम् इति एकेन श्लोकेन अत्र सङ्ग्रहं करोति। अस्य व्याख्यानं ग्रन्थ नाम व्याख्याता कुर्वन् वर्तते श्लोकस्य। कथयति, पुंसि गुणनाभाव औत्वनुड्भिः, तत्र प्रथमं पादं पश्यन्तु, गुणनाभाव औत्वनुड्भिः। पुल्लिङ्गे एतैः केन गुणेन नाभावेन औत्वेन नुडा च। समीचीनं। केन केन गुणः भवति, केन नाभावः भवति, केन औत्वं भवति, केन नुड् भवति इति सर्वं वयं पूर्वं पठितवन्तः स्मः। अतः तानि सूत्राणि अत्र स्मर्तव्यानि भविष्यन्ति। अस्तु, अग्रे कथयति, क्लीबे नुमा च परत्वात्। एवं खलु, क्लीबे नाम नपुंसकलिङ्गे, नुमा च नाम नपुंसकलिङ्गे नुम् इत्यनेन, नुमागमः यः वर्तते तेन, परत्वात् स्त्रीशब्दस्य इयं बाध्यते। स्त्रीशब्दस्य इयं यः प्राप्तः भवति तस्य बाधः क्रियते। इत्यवधार्यताम् इत्यन्वयः, नाम एवं रीत्या अवधारयन्तु, एवं रीत्या अत्र चिन्तयन्तु। अयं वस्तुतः सिद्धान्तः भवति। अतः अतिस्त्रीशब्दे जागरूकैः भाव्यं क्व क्व इयङा भाव्यं क्व क्व च न इति। कथयति अग्रे, इतोपि सरलतया कथयति। तत्र प्रथमे पादे पश्यन्तु, गुण इति अस्ति खलु, केन भवति व्याख्याता कथयति अग्रे, जसि च इति, घेर्ङिति इति च गुणः। द्वाभ्यां सूत्राभ्यां गुणः सम्भवति। जसि च इत्यनेन घेर्ङिति, उभयोः अपि सूत्रयोः पठनम् अस्माभिः पूर्वं कृतमेव वर्तते। सम्यक्। अग्रे नाभावः इत्युक्तं। कथयति, आङो नास्त्रियाम् इति नात्वं। कारिकायाम् अग्रे किं वर्तते, औत्वम्, औत्वविषयः अस्ति। तद् केन भवति तदपि व्याख्याता स्मारयन् अस्ति, अच्छघेः इति औत्वम्। अग्रे कारिकायामस्ति नुट्। कथयति, ह्रस्वनद्यापः इति नुट्, ह्रस्वनद्यापो नुट् इत्यनेन सूत्रेण तत्र नुट् भवति।
इति उक्तम्। एतैः पुंलिङ्गे, पुल्लिङ्गशब्दः यः अतिस्त्री अस्माभिः अत्र साधितः वर्तते, स्त्रियम् अतिक्रान्तः इत्यस्मिन् अर्थे, तत्र पुल्लिङ्गे एतैः तत्र इयङः बाधः क्रियते। समीचीनम्। अपि च एते क्व प्रवर्तन्ते, एते विधयः जसि च घेर्ङिति आङ्गुना स्त्रियाम् अच्छघेः ह्रस्वनद्यापनुट तद् व्याख्यात्र आरम्भे एव सरलतया उक्तमुपरि पश्यन्तु। अथ जष्टाङेङसिङस् आम्ङि एतेषु अतिस्त्रीशब्दस्य इयङ न। सम्यक्। अपि च रूपाणां साधनवेलायाम् अनुपदमेव वयम् एतान् विधीन् तत्र स्मरिष्यामः। कथयति? क्लीबे नुमा च इति तृतीयपादे उक्तं खलु श्लोके। क्लीबे नुमा नाम नपुंसकलिङ्गे नुमा च नाम नुम् इत्यनेन तद् कथयति। इकोज् विभक्तौ इति नुम्। एतेषाम् इयङापेक्षया परत्वादित्यर्थः। नाम स्त्रियाः इति यत् सूत्रं वर्तते खलु, मांशसोः इति वा, एतस्य नाम इति इयं विधानं यद् वर्तते तद् इयं विधानं तस्मात् परत्वम् एतेषां विधीनां वर्तते इति भावः। सम्यक्। इति वार्तिका क्षन्तव्यः श्लोकस्य अन्वयमुखेन अर्थः अस्माकं कृते व्याख्यात्र कृतः, न अर्थः उक्तः। अग्रे कथयति। तत्र मूले पश्यन्तु, व्याख्याता नाम ग्रन्थकारः अपि, मूलग्रन्थकारः अपि श्लोकं क्रमशः व्याख्यान् अस्ति अथवा व्याचक्षणः अस्ति। कथयति। जसि च इत्यनन्तरम् इति गुणः इति शेषः मूले। जसि च इति गुणः इति योजनीयं तत्र व्याख्या श्लोकस्य या क्रियमाणा वर्तते मूले उदाहरणप्रदर्शनपूर्वकं तत्र इति च तत्र इति गुणः इति जसि च इति एतदनन्तरं योजनीयं, तदा वाक्यस्य स्पष्टता भवतां भविष्यति इति व्याख्यातुः अभिप्रायः। जसि च इत्यनन्तरं क्षन्तव्यः जसि च इति गुणः एवं तत्र मन्तव्यं। तर्हि अस्माभिः एतावता प्रथमविभक्तेः एकवचनं द्विवचनं च साधितं खलु। जसि परतः अतिस्त्री अस् इत्यवस्थायाम् इयं प्राप्तः, परन्तु इयं प्रबाध्य परत्वात् जसि च इत्यनेन गुण एव अत्र भवति। समीचीनं। ततः तत्र अतिस्त्रे अस् अयादेशः स्त्रय् अस् अतिस्त्रयस् एवं खलु। इत्येवं रीत्या तत्र गुणः भवति। सम्यक्। अपि च भवन्तः अत्र नाम स्त्रीशब्दं यदि पश्यामः तत्र तु अस्माभिः गुणः न कृतः, तत्र तु परत्वात् गुणस्य प्रवृत्तिः न जाता, तत्र तु स्त्रियः इत्येव अस्माभिः जसि परतः साधितं। तर्हि तत्र किं परत्वात् इयङादेशं गुणः न बाधते वा इति चेत् न। कुतः? यतः ह्रस्वान्तस्यैव अङ्गस्य गुणः जसि च इत्यनेन उच्यते। स्त्री इत्यत्र तु दीर्घः वर्तते, अत्र समासे तस्य ह्रस्वत्वेन लाभः जातः वर्तते, अर्थात् प्राप्तिः जाता वर्तते इति कृत्वा प्रकृते तत्र इयङः बाधः एव भवति। इयङं प्रबाध्य तत्र गुणः एव प्रवर्तते। गुणे अयादेशे च रूपम् इति व्याख्यात्रा उक्तम् इति प्रथमा विभक्तिः सिद्धा। मूले सम्बोधनचर्चां करोति अग्रे। हे अतिस्त्रे, हे अतिस्त्रे, द्विवचने हे अतिस्त्रियौ, बहुवचने हे अतिस्त्रियः एवं कथयति। समीचीनं। कथयति तत्र
पश्यन्तु, स्त्रियः स्त्रयः इत्यनयोः भेदः अस्ति खलु। गुणे परतः अतिस्त्रयः इति रूपं, हरयः इति वत् रूपं साधितं। स्त्रीशब्दे तु जसि परतः स्त्रियः इति रूपं साधितम्। अतः अयम् अकार इकारयोः सूक्ष्मभेदः वर्तते। अस्तु, तर्हि सम्बोधने हे अतिस्त्रियौ इति समीचीनम्। एकवचने हे अतिस्त्रे इति भवति। तत्र व्याख्याता कथयति, ह्रस्वस्य गुणः इति गुणे अतिस्त्रीसु गुणः, अतिस्त्रे सु कथयति। एङ् ह्रस्वात् इति सम्बुद्धिलोपः, एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सम्बुद्धेः लोपः एव भवति। समीचीनं। तर्हि का स्थितिः जायते? अतिस्त्रे, हे अतिस्त्रे इति खलु लभ्यते। द्विवचने मूले पश्यन्तु, अतिस्त्रियौ। द्विवचने तु अजादिविभक्तिः परतः भवति, अतः अत्र तु इयङादेशः प्रवर्तते एव, अतिस्त्रियौ। बहुवचने इयङादेशः न भवति। प्रथमा बहुवचनवदेव तत्र सम्बोधनबहुवचनमपि, तत्र हे अतिस्त्रियः इत्येव तत्र रूपं भवति। समीचीनम्। ततः तत्र अग्रे कथयति, वांशसोः इत्यनन्तरम् इयङ् विकल्पः इति शेषः मूले प्रथमा साधिता, द्वितीया साधिता, इदानीं तत्र द्वितीयायाः विभक्तेः उपक्रमः। सम्यक्। तत्र कथयति वांशसोः, एतदनन्तरम् इयङ् विकल्पः इति शेषः, नाम इयङ् विकल्पः इति तत्र कथनीयम् इति भावः। मूले वांशसोः इति इयङ् विकल्पः किं रूपं तर्हि? अतिस्त्रियम् अतिस्त्रीम् इति रूपद्वयं भवति। सम्यक्। ततः प्रकृते कथयति अमि इयङ् पक्षे रूपं। वांशसोः इत्यनेन अमि परतः इयङ् पक्षे रूपं किं भवति? अतिस्त्रियं, स्त्रियम् इति वदेव। कथयति अग्रे, अतिस्त्रीम् इयङभावपक्षे अमिपूर्वः, एवं खलु। यथा हरिम् इति साध्यते, तद्वत् अतिस्त्रीम् इति रूपं भवति। द्विवचने तु अतिस्त्रियौ इत्येव रूपं भवति मूले, नाम इयङादेशः भवत्येव, अतिस्त्रियौ। बहुवचने शसि परतः अपि विकल्पेन इत्युक्तं खलु वांशसोः इत्यनेन, अतः तत्र कथयति अतिस्त्रिय इति कथयति वांशसोः इति इयङ्, नाम विकल्पेन इयङ् भवति शसि परतः अपि। अतः इयङः पक्षे अतिस्त्रियः इति प्रयोगः भवति। इयङाभावपक्षे तत्र हरीन् इतिवत् अतिस्त्रीन् इति रूपं भवति। तदेव पूर्वसवर्णदीर्घः भवति, तस्मात् ससोनः पुंसि इत्यनेन सकारस्य नकारादेशः क्रियते। ततः अतिस्त्रीन् इति रूपं तत्र सिद्धं भवति। सम्यक्। तदेव व्याख्याता कथयति अतिस्त्रीन् इति, नाम इयङभावपक्षे, नाम इयङः अभावपक्षे पूर्वसवर्णदीर्घे तस्माच्छसः इति नात्वं, तस्माच्छसो नः पुंसि इत्यनेन तत्र नात्वं भवति, नाम नाभावः भवति इति भावः। नैव अतिस्त्रीन् इति तु विषयः जातः। अतिस्त्रीन् इत्यत्र तस्माच्छसो नः पुंसि इत्यनेन नात्वम्, ओहो सत्यं सत्यम्, अहं नात्वम् इति दृष्ट्वा भ्रान्तः। मया चिन्तितम् एतद् तृतीयाविभक्तेः एकवचनस्य विषयः वर्तते। नत्वम् इति वक्तव्यं खलु। अतः यदि भवतामपि पुस्तके अयं दोषः, तर्हि तद् भवद्भिः सम्यक् कर्तव्यः। ततः आकारः परिमार्जनीयः, तावदेव। तत्र नात्वम् इति जातं वर्तते, नत्वम् इति कर्तव्यम्। यदि भवतां पुस्तके सम्यक्, तर्हि तु चिन्ता नास्ति। यतः तस्मात् छसो नः पुंसि इत्यनेन नत्वं खलु विधीयते, नात्वं न विधीयते। अस्तु, तर्हि अतिस्त्रीन् इति रूपं तत्र सिद्धं भवति। अग्रे कथयति
इदानीं तृतीयाविभक्तेः उपक्रमः व्याख्याता कथयति टा अतिस्त्रिणा मूले तत्सम्बद्धं किमपि रूपं दत्तं वा सत्यं दत्तम् अतिस्त्रिणा इति उक्तं तत्र कथयति इयं बाधित्वा परत्वात् आमो नास्त्रियाम् इति नात्वम् आम् अत्र नात्वम् इति युज्यते अतः ना इति आदेशः तत्र क्रियते इति भावः अतः अतिस्त्री न नकारस्य णत्वं भवति अतिस्त्रिणा इति रूपं तत्र सिद्धं भवति समीचीनं कथयति भ्यामादिषु अविकृतं नाम भ्यामादिषु तत्र या कापि विकृतिः नास्ति तृतीया द्विवचने भ्यां भवति अतिस्त्रिभ्यां बहुवचने अतिस्त्रिभिः इति रूपं भवति ङे अतिस्त्रिये तत्र मूले पश्यन्तु घेर्ङिति अतिस्त्रिये इति न अतिस्त्रये इति हरये इति वत् सम्यक् व्याख्याता कथयति इयङं बाधित्वा परत्वात् घेर्ङिति गुणे अयादेशः परत्वात् तत्र घेर्ङिति इत्यनेन गुणः प्रवर्तते घिसंज्ञा अस्ति एव इति कृत्वा ह्रस्व इकारान्तत्वात् सम्यक् गुणे सति अयादेशः भवति अतः तत्र अतिस्त्रे ए अयादेशे सति अतिस्त्रय ए अतिस्त्रये इति रूपं तत्र भवति अग्रे कथयति ङसि ङसोः परन्तु चतुर्थी द्विवचने अतिस्त्रिभ्याम् इति पूर्ववदेव बहुवचने अतिस्त्रिभ्यः इति पूर्ववद् तत्र नैव पूर्वं तु अतिस्त्रिभिः इति आसीत् अधुना भ्यसि सति अतिस्त्रिभ्यः इति च रूपं तत्र अस्माभिः अवगन्तव्यं सम्यक् अग्रे कथयति ङसि ङसोः अर्थात् पञ्चमी विभक्तेः एकवचने षष्ठी विभक्तेः च एकवचने अतिस्त्रेः इति रूपं मूले पश्यन्तु अतिस्त्रेः इति रूपद्वयं दत्तम् अर्थात् पञ्चमी एकवचनस्य षष्ठी एकवचनस्य च कथयति परत्वात् घेरङ् इति गुणे गुणः भवति अतिस्त्रे अस् ङसि ङसोश्च इति पूर्वरूपम् एतेन पूर्वरूपं भवति अतिस्त्रेस् सस्य ऋत्वविसर्गे सति हरेः इति यथा रूपं साधितं तद्वत् अतिस्त्रेः इति रूपं च तत्र सिद्ध्यति सम्यक् ततः सप्तमी विभक्तेः षष्ठी विभक्तेः एकवचनेपि एवमेव वर्तते पञ्चमी द्विवचने अतिस्त्रिभ्यां बहुवचने अतिस्त्रिभ्यः इति एवं रीत्या रूपद्वयं भवति षष्ठी द्विवचने कथयति अतिस्त्रियोः इयं मूले पश्यन्तु अतिस्त्रियोः इत्युक्तम् अत्र ओसि परतः इयङादेशे सति अतिस्त्रियोस् सस्य ऋत्वविसर्गे सति अतिस्त्रियोः इति रूपं सिद्धं भवति आमि परतः मूले उदाहरति अतिस्त्रीणां कथयति आमि इयङं बाधित्वा परत्वान्नुडि नाम परत्वान्नुडेव अत्र भवति अतः अति स्त्री नाम इति दीर्घेणत्वं नैव अतिस्त्री नाम इति भवति अतिस्त्री इति लघु अस्ति खलु तत्र अतः तस्य नाम इत्यनेन दीर्घः भवति अतिस्त्रीणाम् अणत्वं च भवति अतिस्त्रीणाम् अटुकुमानम् इत्यनेन णत्वे सति अतिस्त्रीणाम् इति रूपम् अत्र भवति अग्रे कथयति इयङं बाधित्वा सप्तमी विभक्तेः एकवचनविषये कथयति इयङं बाधित्वा परत्वात् अच्छघेः मूले उक्तं खलु अच्छघेः अतिस्त्रियोः कथयति अच्छघेः घेः नाम एतेन अतिस्त्री ङि इत्यवस्थायां ङि स्थाने औ इति आदेशः अतिस्त्री इत्यत्र अन्ते च यः इकारः तस्य स्थाने अकारः इति आदेशः अतः अतिस्त्र औ मेलनेन तत्र वृद्धौ सत्याम् अतिस्त्रौ इति रूपं सिद्धं भवति द्विवचने तत्र अतिस्त्रियोः इति वर्तते ओसि परतः तत्र इयङादेशे सति अतिस्त्रिय ओस् अतिस्त्रियोस् सस्य ऋत्वविसर्गे सति अतिस्त्रियोः इति रूपं सिद्धं भवति सम्यक् बहुवचने तावत् सुप्रत्ययः भवति तस्य सु इति अवशिष्यते आदेशप्रत्ययोः इत्यनेन षत्वे सति अतिस्त्रिषु इति रूपं च तत्र सिद्धं भवति सम्यक्
इति श्लोकेन आदौ सङ्ग्रहं कृतवान्। तदनन्तरं वस्तुतः श्लोके यः विषयः उक्तः सः दीक्षितस्य नैजः न, ग्रन्थकारस्य नैजः न, शास्त्रीया व्यवस्था तेन नाम सूत्रेषु बाध्यः बाधकभावः तेन श्लोकमाध्येन उपस्थापितः, तावदेव। समीचीनम्। अग्रे कथयति, अथ पुंसि पूर्वश्लोकसिद्धम् एव अर्थं बालबोधनाय लघुतरोपायेन सङ्गृह्णाति इति। किमपि नास्ति, अग्रे प्राक्तनम् एव विषयं कथयन्नस्ति ग्रन्थकारः, परन्तु पुल्लिङ्गे एव व्यवस्थां कथयन्नस्ति। अपि च अस्माभिः पूर्वं क्लीबेनुमा च स्त्रीशब्दस्य इयङ् इत्यवधार्यता इति क्लीबपक्षे चर्चा न विहिता वर्तते। क्लीबपक्षीयानि रूपाणि तु अग्रे द्रष्टव्यानि वर्तन्ते। इदं स्त्रीलिङ्गः शब्दः, स्त्री इति शब्दः पुल्लिङ्गे समासकारणात् यथा समुपलब्धः भवति, तत्र का व्यवस्था तद्विषये एव अस्माभिः तावता पठितं। नाम गुणनाभावौ त्वनुड्भिः परत्वात् पुंसि बाध्यते इत्यवधार्यताम्, एतावत् पर्यन्तम् अस्माभिः ज्ञातं वर्तते। क्लीबेनुमा च स्त्रीशब्दस्य इयङ् इत्यवधार्यताम् इति तु अग्रे ज्ञास्यते। नाम उभय पुल्लिङ्गे नपुंसकलिङ्गे च कथम् अत्र इयङः बाधः भवति, क्व च केषु केषु स्थलेषु बाधः भवति, तदत्र उक्तं वर्तते, तावदेव। अग्रे कथयति, ओकारस्य औकारे च इत्यादिना नैव, सत्यं सत्यं, व्याख्यात्र किम् आरब्धं, पुंसि पूर्वश्लोकसिद्ध, अथ पुंसि पूर्वश्लोकसिद्धमेव अर्थं, नाम एतावता यत् पठितं तदेव अग्रे उच्यमानं वर्तते। बालबोधनाय लघुतरोपायेन सङ्गृह्णाति, नाम बालानां बोधनाय सौकर्येण सरलतया च बोधनाय लघुतरेण उपायेन, नाम अतीव लाघवेन तत्र इतोपि सङ्ग्रहं करोति एतस्य विषयस्य। एवं खलु। कथं वर्तते श्लोकः, ओस्यौकारे चेत्यादिना, मूले पश्यन्तु, ओस्यौकारे च नित्यं स्यात् अंशसोऽस्तु विभाषया यादेशोचिनान्यत्र स्त्रियाः पुंस्युपसर्जने। व्याख्याता कथयति, उपसर्जनत्वदशायां पुंसि विद्यमानस्य स्त्रीशब्दस्य अचीयः इयादेशः स्त्रियाः इति सूत्रविहितः, सः ओसि षष्ठी सप्तमी द्विवचने, अर्थात् ओसि इत्यस्य अर्थं कथयन्नस्ति, औकारे च अर्थात् प्रथमा द्वितीया द्विवचने च नित्यं स्यात्, अंशसोऽस्तु विभाषा विकल्पेन विभाषया अर्थात् विकल्पेन स्यात्, उक्तचतुर्भ्यः अन्यत्र तु अचि अचि नाम अचि परतः सर्वत्र इयादेशः न स्यादिति योजना। किमपि नास्ति, यदेतावत् पर्यन्तम् अस्माभिः पठितं तस्य एव अत्र व्याख्यानम् एतेन श्लोकेन सरलतया क्रियमाणं वर्तते। तत्र स्त्रियाः पुंस्युपसर्जने इत्युक्तं, नाम अत्र स्त्रीशब्दः उपसर्जनभूतः वर्तते। अतिस्त्री इत्यत्र नाम गौणत्वं भजते। कुतः? यथा अतिस्त्री का, अतिस्त्री इति शब्देन कस्याश्चित् स्त्रियः अर्थः अवगम्यमानः भवति वा? न खलु। यः स्त्रियः अतिक्रमणं कृतवान् अस्ति कस्मिंश्चिदपि सन्दर्भे, तर्हि सः जनः, सः पुरुषः अत्र अतिस्त्रीः भवति। समीचीनं। तत्र अतः एव अत्र स्त्रीशब्दः उपसर्जनभूतः, अर्थात् गौणः वर्तते, मुख्यः नास्ति, अर्थात् अनुपसर्जनः नास्ति। अतः एतादृशस्थले तु ओसि औकारे च, नाम षष्ठीद्विवचने सप्तमीद्विवचने औकारे प्रथमाद्विवचने प्रथमा द्वितीया द्विवचने च परतः नित्यं नाम नित्यतया इयम् आदेशः भवति। इयादेशः इत्युक्तं खलु श्लोके, इयादेशः नाम इयङादेशः भवति। अंशसोऽस्तु विभाषया, नाम तदेव वांशसोः इति वचनेन विकल्पेन तत्र भवति। यादेशोचिनान्यत्र स्त्रियाः
पुंस्यनुपसर्जने तर्हि एतानि स्थलानि विहाय अन्यत्र तु इयङादेशः न भवति। क्व पुंसि उपसर्जने पुंलिङ्गे यदा उपसर्जनभूतः स्त्रीशब्दः लब्धः भवति इति व्याख्यात्रापि अर्थः उक्तः एव। अस्माभिः अपि स एव अर्थः अथवा मूलश्लोकस्य अर्थः एव अनुसृतः। अतः अत्र तथा विशेषः यः कोऽपि नास्ति, पठितं विषयम् एव सरलतया अत्र उक्तवान् वर्तते दीक्षितः, तावदेव। अयं श्लोकः यदि पूर्वम् उक्तः विषयः भवताम् अवगतश्चेत् तर्हि अयं श्लोकः ग्राह्यः एव इत्यपि नास्ति। परन्तु ग्रन्थकारः स्वतन्त्रः तस्य ग्रन्थस्य निर्माणे, अतः सः अपि तत्र एतादृश श्लोकान् स्वनिर्मितान् तत्र उपस्थापयति ग्रन्थे तत्र पाठकस्य रुचेः वर्धनाय। अस्तु। एवञ्च स्त्रीशब्दः पुल्लिङ्गे यदा लब्धः भवति समासकारणात्, तत्र व्यवस्था अस्माभिः एतावता ज्ञाता श्रुता। अधुना तावत् तत्र नपुंसकलिङ्गे यदा स्त्रीशब्दः लब्धः भवति तदा तत्र का व्यवस्था इत्यस्मिन् विषये इदानीम् अग्रे अस्माभिः पठनीयं वर्तते। कथयति व्याख्याता, क्लीबेतु नुम् इति मूले उक्तं खलु, क्लीबेतु नुम्। अपि च पूर्वं प्रथमश्लोकस्य पश्यन्तु, क्लीबे नुमा च स्त्रीशब्दस्य इयङ् इत्यवधार्यतां। नाम इयङ् इति बाध्यते इति। नाम नपुंसकलिङ्गे नुमा एषः इयं बाध्यते, अस्य इयङः बाधः क्रियते इति भावः। समीचीनं। कथयति, इयङं बाधते इति शेषः। नाम क्लीबे, तत्र क्लीबे तु नुम् इति यदुक्तं तत्र इयङं बाधते इति अस्माभिः अतिरिक्तं योजनीयं। तद् योजयित्वा अर्थः अत्र वाक्यस्य अस्य ज्ञेयः। प्रसङ्गानुरोधेन च इयङं बाधते इत्येव च अत्र योजयितुं युज्यते अपि। तर्हि तत्र नपुंसकलिङ्गे तु तत्र इयङं प्रबाध्य नुं प्रवर्तते। कथं प्रवर्तते तत्सर्वम् अग्रे इदानीं द्रष्टव्यं वर्तते। प्रथमाविभक्तेः एकवचने अतिस्त्री इति रूपं वर्तते। कथं नपुंसकलिङ्गत्वं, कथं समासः, कथयति अग्रे। स्त्रियम् अतिक्रान्तं कुलम् अतिस्त्री। अत्र कुलं विशेष्यत्वेन अध्याह्रियते। तस्य विशेषणमिदं किम्, अतिस्त्री। खलु, नाम स्त्रियम् अतिक्रान्तं वर्तते यत् कुलं, तत् कुलम् अतिस्त्री इति भवति। कुल इति शब्दश्च नपुंसकलिङ्गे प्रसिद्धः। अतिस्त्री इत्यस्मात् सुप्रत्ययः भवति। नैव, अतिस्त्री इति भवति खलु, सत्यं। तस्य तदेव अत्र उपसर्जनह्रस्वः, गोस्त्रियोरुपसर्जनस्य अतिस्त्री इति लभ्यते। इदं नपुंसकलिङ्गे वर्तते। कुतः? तत्पुरुषत्वात्, प्रकृते। यस्मिन् अर्थे तत्पुरुषः अत्र विहितः वर्तते सः तत् किञ्चन नपुंसकं वर्तते। किं? कुलं। नाम नपुंसकलिङ्गे वर्तते इति भावः। अतः अग्रे कथयति, स्वमोर्नपुंसकात् इति लुकु इति सुलुकु। नाम स्वमोर्नपुंसकात् इत्यनेन तत्र सोः लुक् भवति, सु इत्यस्य लुक् भवति। समीचीनम्। अतः तत्र अतिस्त्री सु इत्यवस्थायां स्वमोर्नपुंसकात् इत्यनेन सोर्लुकि सति अतिस्त्री इत्येव सिद्ध्यति। यथा दधि, वारि, मधु इत्यादीनि रूपाणि साधयामः खलु, तद्वत् नपुंसकलिङ्गस्य अयं विषयः विस्तरेण नपुंसकलिङ्गप्रकरणे पठिष्यते। परन्तु प्रकृते सन्दर्भानुसारं प्रसङ्गानुसारं च चर्चा उपस्थिता वर्तते। अतः इदं सर्वम् अत्रापि उच्यमानं वर्तते। समीचीनम्।
द्विवचने पश्यन्तु, अतिस्त्रीणी इति रूपं वर्तते। कथयति, अतिस्त्री औ इति स्थिते नपुंसकाच्च इति औङः शीभावः, नपुंसकाच्च इत्यपि सूत्रम् अग्रे पठिष्यते। सम्यक्। शी इत्यस्य ई अवशिष्यते। का स्थितिः जाता? अतिस्त्री ई। अग्रे कथयति, इयं बाधित्वा परत्वात् इकोच् विभक्तौ इति नुम्। सम्यक्। अत्र इयं प्राप्तः आसीत् स्त्रियाः इत्यनेन, परन्तु तस्य बाधः भवति, तद् प्रबाध्य परत्वात् नाम अष्टाध्याय्यां स्त्रियाः इत्यपेक्षया इकोच् विभक्तौ इति परतः परत्वं भजते, अतः तेन नुम् भवति। स्त्री अतिस्त्री इति शब्दस्य, अतः अतिस्त्री न ई मेलनेन अतिस्त्रीणी तदनन्तरम् णत्वं भवति अतिस्त्रीणी। अग्रे कथयति व्याख्याता, असर्वनामस्थानत्वान्न दीर्घः, नाम परतः शी इति वर्तते, औ इत्यस्य स्थाने विहितः वर्तते, अतः तस्य सर्वनामस्थानसंज्ञा नास्ति, यतः सुडनपुंसकस्य शिसर्वनामस्थानं शिसर्वनामस्थानं सुडनपुंसकस्य इत्येव उच्यते। सर्वनामस्थानत्वाभावे कुतः तत्र दीर्घः न प्रवर्तते चेत्, दीर्घः येन उच्यते तस्य कृते सर्वनामस्थानसंज्ञकः परतः अपेक्षितः, सर्वनामस्थाने च सम्बुद्धौ इत्यनेन। सखा इत्यादिषु पठितं खलु, एवं खलु। अतः दीर्घो न भवति, नाम अति स्त्रिन् नुमः अनन्तरं स्त्री इत्यत्र इकारस्य दीर्घो न भवति इति भावः, एवं खलु। अतः णत्वे च सति अतिस्त्रीणि इति रूपं तत्र सिद्धं भवति। समीचीनं। बहुवचने अति, तत्र मूले पश्यन्तु, मूले बहुवचनस्य सत्यम् अतिस्त्रीणि इति रूपं वर्तते। अत्र जस् प्रत्ययः परतः भवति, अतिस्त्री जस्, ततः कथयति व्याख्याता, जश्चसोः शिः इत्यनेन जसः स्थाने शि इति विधीयते। अतिस्त्री शि, शि इत्यस्य इ अवशिष्यते, अतिस्त्री इ। सम्यक्। कथयति, स्त्रियाः इति इयङं जसि च इति गुणं च बाधित्वा नुम्, अत्र नुम् भवति, केन? इकोचि विभक्तौ। का स्थितिः जाता? अतिस्त्रिन् इ। कथयति, श्रीसर्वनामस्थानमिति सर्वनामस्थानत्वात्, अत्र सर्वनामस्थानसंज्ञा अस्ति, कुतः? विशेषविहितत्वात् शिसर्वनामस्थानम् इत्युक्तं खलु। जसः शि इति आदेशः विहितः वर्तते, तस्य इ अवशिष्यते, अतः अस्य सर्वनामस्थानसंज्ञापि शिसर्वनामस्थानम् इत्यनेन विधीयते। तेन किं प्रयोजनं तस्य चेत्, दीर्घो भवति, केन? सर्वनामस्थाने च सम्बुद्धौ नान्तस्य उपधायाः दीर्घः भवति, अतः स्त्रिन् इत्यत्र यः इकारः वर्तते तस्य दीर्घो भवति, अतिस्त्रीन् इ, अतिस्त्रीणि णत्वम्, अतिस्त्रीणि इति च रूपं तत्र सिद्धं भवति। समीचीनम्। इति प्रथमा विभक्तिः। सम्बोधने अत्र तदेव ह्रस्वस्य गुणः इत्यादिकं कृत्वा प्रथमाविभक्तेः एकवचने हे अतिस् न सम्बोधनप्रथमा एकवचने हे अतिस्, तत्र हे अतिस्त्रे, तत्र विकल्पेन वक्ष्यते। अग्रे पक्षे अत्र हे अतिस्त्री इत्यपि रूपं भवति, सा च व्यवस्था नपुंसकलिङ्गे विकल्पेन अत्र वक्ष्यते, नाम गुणस्य व्यवस्था वैकल्पिकी यत्र वर्तते तद् अग्रे वक्ष्यते। समीचीनं। द्विवचने तु हे अतिस्त्रिणी इत्येव तत्र रूपं भवति, एवं खलु। ततश्च तत्र बहुवचने हे अतिस्त्रीणि इति,
तद् द्विवचनं बहुवचनं तु प्रथमाद्विवचनं बहुवचनवदेव सम्बोधने अपि अवगन्तव्यं। समीचीनं। तत्र आम् अतिस्त्री अतिस्त्रीणि अतिस्त्रीणि इति इमानि त्रीणि रूपाणि तु मूले अपि प्रदत्तानि वर्तन्ते। सम्यक्। इदानीम् अग्रे तृतीया विभक्तिः वर्तते। तत्र मूले एकं रूपं दत्तमस्ति अतिस्त्रीण। व्याख्याता कथयति टा अतिस्त्रीण अर्थात् टा अर्थात् तृतीया विभक्तेः एकवचने उदाहरणप्रदर्शनं क्रियते इति भावः। तत्र अतिस्त्रीण इति उदाहरणं कथयति इयं नुमञ्च बाधित्वा नावः। अत्र इयङपि न भवति नुमपि न भवति, साक्षात् टा तत्र टा स्थाने न इति भवति खलु। अतिस्त्री न ततः णत्वे सति अतिस्त्रिण इति रूपं सिद्धं भवति। आङो नास्त्रियाम् इत्यनेन खलु न भवति, अतः एवं खलु। द्विवचने भ्यामि सति अतिस्त्रिभ्यां, बहुवचने भिसि सति अतिस्त्रिभिः इति रूपं भवति। सम्यक्। अग्रे कथयति ङे प्रभृतौ अजादाविति। मूले पश्यन्तु। ङे प्रभृतौ अजादौ नाम ङे ङसि ङस् आम् ङि ओस् इत्येतेषु इति कथयति। मूले पश्यन्तु, पङ्क्तिं समग्रां मूले पठामः आदौ। ङे प्रभृतौ अजादौ वक्ष्यमाणपुंवदभावात् पक्षे प्राग्वद्रूपम्। नाम ङे इत्यतः आरभ्य यत्र यत्र अजादिः विभक्तिः परतः आगमिष्यति अथवा अस्ति तत्र अतिस्त्री इति नपुंसकलिङ्गे विद्यमानस्य विकल्पेन पुंवदभावः वक्ष्यते। नाम एकस्मिन् पक्षे पुंवदभावः भवति, अपरस्मिन् पक्षे नपुंसके एव सः शब्दः तिष्ठति। तस्मात् तत्र पुंवदभावे सति तु यथा पूर्वम् अस्माभिः अतिस्त्रीशब्दः पुंलिङ्गे साधितः, तानि एव रूपाणि भविष्यन्ति। तदेव कथयति प्राग्वद्रूपं। नपुंसकलिङ्गे तु तत्र भिन्ना व्यवस्था, नुमादिकं भविष्यति। तदेव व्याख्याता तत्र, नाम अस्याः पङ्क्तेः व्याख्यानं कुर्वन् कथयति ङे ङसि ङस् आम् ङि ओस् इत्येतेषु तृतीयादिषु भाषितपुंसकं पुंवदगालवस्य इति एकं सूत्रमग्रे पठिष्यते। कथयति यदि पुंवदभावस्य वक्ष्यमाणत्वात् अयं पुंवदभावः अग्रे वक्ष्यते। पुंवदभावपक्षे पुल्लिङ्ग अतिस्त्रीशब्दवत् रूपम् एवं खलु। तत्र तद्वदेव रूपं भवति। कथयति पुंवत्वाभावपक्षे नुमि वारिवद्रूपमित्यर्थः। तत्र वारिवद्रूपं भवति पक्षे, एवं खलु। उक्तमेव मूले पश्यन्तु अतिस्त्रये अतिस्त्रिणे पुंवदभावपक्षे अतिस्त्रये नाम इयं भवति। नैव इयं तु न भवति, तत्र इयं तु बाधः परत्वात् घेरङिति इत्यनेन क्रियते, अतः अतिस्त्रये इति भवति। नपुंसकलिङ्गपक्षे नुं भवति, अतिस्त्रिणे इति रूपं भवति, वारिणे इतिवत्। अस्तु, तदपि व्याख्याता अग्रे कथयति। ततः पूर्वं व्याख्यात्रा अन्यत् किमपि उच्यमानं वर्तते। कथयति टायां तु पुंवत्वे तदभावे च पुंवत्वे तदभावे च नात्वे रूपे विशेषाभावात् ङे प्रभृतौ इत्युक्तम्। एवं खलु। वस्तुतः चतुर्थी एकवचनादारभ्य पुंवदभावविकल्पः इति नास्ति, तृतीयातः एव अस्ति। कुतः? तृतीयादिषु भाषितपुंसकं पुंवदगालवस्य इत्युच्यते। तत्र तृतीयादिषु इत्युच्यते, चतुर्थ्यादिषु इति नोच्यते। तदेव कथयति। नाम तत्र पुंवत्वे तदभावे च, नाम तत्र पुंवदभावः अस्ति एकस्मिन् पक्षे विकल्पेन, अपरस्मिन् पक्षे च नपुंसकत्वमेव वर्तते। तथापि नात्वे नाम टास्थाने नादेशे कृते रूपे विशेषाभावात्, नाम रूपे भेदः एव नास्ति, व्यत्यासः एव नास्ति, अतिस्त्रिणा इत्येव भवति विशेषाभावात् ङे प्रभृतौ इत्युक्तम्। अतः
एतद् विचिन्त्यैव मूले ङे प्रभृतौ इत्युक्तं। समीचीनम्। आं तर्हि तत्र द्विविधं रूपं भवति चतुर्थीविभक्तेः एकवचने। पुंवत्वे तु तत्र नुमागमः न भवति। घेन इत्यनेन गुणे सति तदेव कथयति व्याख्याता अतिस्त्रिये इति। कथयति पुंवत्वे घेन इति गुणः अयादेशः, घेन इत्यनेन गुणः भवति, अयादेशश्च तत्र भवति इति। अतिस्त्रये इति रूपं हरये इति वत् सिद्ध्यति इति भावः। समीचीनं। ततः कथयति अतिस्त्रिणे, नाम यस्मिन् पक्षे पुंवद्भावः न भवति। कथयति पुंवद्भावे नुमि रूपम् इकोचि विभक्तौ, एवं खलु। तेन नुं भवति अतिस्त्रि न ङे, ङे इत्यस्य ए अवशिष्यते। अतिस्त्रिणे नकारस्य णत्वे सति अतिस्त्रिणे इति रूपं तत्र सिद्धं भवति। सम्यक्। कथयति अग्रे इह उभयत्रापि गुणेन नुमा च इयं बाध्यते इति। इह उभयत्रापि अतिस्त्रिणे इत्यत्र कथयति मूले अतिस्त्रिणे उभयत्र नाम क्वा प्रायः अग्रे अतिस्त्रेः अतिस्त्रिणः इति पञ्चम्याः षष्ठ्याः चापि विषयं कथयन् अस्ति। तथा न स्यात्, परन्तु यतोहि एतावता पञ्चम्याः विषयः नारब्धः वर्तते, परन्तु पुंवत्वाभावे नुमि रूपम् इत्युक्तं खलु। उभयत्रापि सत्यम् उभयत्र नाम पुंवद्भावपक्षे अपि च नपुंसकलिङ्गपक्षे अपि पुंवद्भाव तत्र कथयति गुणेन नुमा च इयं बाधते। पुंवद्भावपक्षे तु घेर्ङिति इति गुणेन इयङः बाधः भवति। नपुंसकलिङ्गे तावत् नुम इकोच विभक्तौ इत्यनेन यः नुं विधीयते तेन इयङः बाधः भवति, इयं न प्रवर्तते इति भावः तत्र भवति। अतः इयं युक्तं रूपं नपुंसकलिङ्गे अपि चतुर्थीविभक्तेः एकवचने सुतरां न भवति इति भावः। सम्यक्। चतुर्थी द्विवचने अतिस्त्रिभ्यां, भ्यसि सति बहुवचने अतिस्त्रिभ्यः इति रूपद्वयं तत्र भवति। समीचीनम्। ततः अग्रे पञ्चमी विभक्तेः एकवचने षष्ठीविभक्तेः च एकवचने युगपत् उच्यमानं वर्तते। तत्र रूपद्वयं नाम द्विः समानानि रूपाणि मूले दृश्यन्ते। पश्यन्तु किम् अतिस्त्रेः अतिस्त्रिणः अतिस्त्रेः अतिस्त्रिणः अर्थात् पञ्चमी एकवचनं षष्ठी एकवचनं च इति भावः। कथयति व्याख्याता अतिस्त्रेरिति नसिङसोः पुंवत्वपक्षे घेरङिति गुणे अतिस्त्रे अस् नसिङसोश्चिति पूर्वरूपम् अतिस्त्रेस् सस्य ऋत्वविसर्गसते सति हरेः इतिवत् अतिस्त्रेः इति रूपं सिद्ध्यति। सम्यक्। पुंवद्भावाभावपक्षे नाम यत्र नपुंसकत्वेनैव ग्रहणं भवति तत्र किं रूपम् अतिस्त्रिणः। कथयति व्याख्याता अतिस्त्रिण इति कथयति नसिङसोः पुंवत्वाभावपक्षे नाम तस्य अभावः यस्मिन् पक्षे भवति नुमि रूपं, नुमि सति इदं रूपं भवति इति भावः। समीचीनम्। अतः अतिस्त्रि न अस् अतिस्त्रिणस् णत्वम् अतिस्त्रिणस् सस्य ऋत्वविसर्गे सति अतिस्त्रिणः इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। अग्रे कथयति इहापि उभयत्र नाम पुंवद्भावपक्षे पुंवद्भावाभावपक्षे अथवा पुंवत्वाभावपक्षे कथयति इहापि उभयत्र गुणनुम्भ्याम् इयं बाध्यते। अत्रापि गुणेन नुमा च घेरङिति गुणः नुम् इति च इकोच विभक्तौ इत्यनेन तत्र इयङः बाधो भवति इति भावः। सम्यक्। द्विवचने पञ्चमी द्विवचने अतिस्त्रिभ्यां बहुवचने अतिस्त्रिभ्यः षष्ठी द्विवचने
यद्रूपम् अस्ति तद्विषये ततः वयम् अग्रिमपाठे द्रक्ष्यामः। समीचीनम्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे 13 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।